कलियुगे प्रथम पदे जुम्मुद्वीपे भरतवर्षे भरतखंडेह दक्षिण दिग्भागे प्रदेशे कृष्णा गोदावरी मध्य देशे अस्म वर्तमान व्यवहार श्रीचांद्रमाश्री विश्वामसुनाम संवत्सरेतरायणत ज्येष्ठमा सेक्लपक्षेष्टम्यांवासरस्थ भूम्वासरे शुनक्षत्रे शुभकर्ण ये बंगल में से इसमें से स्तायम सुभातिधो श्रीमान देवता हैं जना लोक कल्याण आर्धम धार्मिक शक्ति से वल्ली देवसेना स्वेता सुभ्रवन्यस्वर स्वामी देवता प्रसाद सिद्धि अर्धम अनुग्रह प्रसाद जैसी द्यार्धम देवता प्रसाद जैसी सुब्रह्मण्येश्वर स्वामी देवता अभिषेकं करिष्ये सुब्रह्मण्येश्वर आयन महाध्यायामि ध्यान रूप्यं व्याबाह्यं न रूप्यं अभ्यासनादक्षदां रूप्यं या वर्णार्थ अलंकरणार्थे उसपे अपोहिषा पदों पाघ्यंसमर्पयामी अस्त्रो अर्घ्यम सामर्पया मुखे आचरण सामर्यामी अपोहिष्टाया भुवस्ता हेरणा चक्षसे योगस्वत मोरस तस्जय तन हसते अन्सक्षकोचन तथा जन शुद्ध व्यस्ना सामयामी ओम श्री पार्वतीपुत्र मं पावल्ली स त्वत्पादपङ्केजसेवा रतोऽहं त्वदीयां मृतिं देवा भाषाकतां कर्तुमारब्धवानस्मि सङ्कल्पसिद्धिं कृताध्वं कुरु त्वं भजे त्वां सदानन्दरूपं महानन्दतारमाध्यं परिसंकलत्रोल्लसत्पार्श्वयुग्मं परेण्यं विरूपाक्षपुत्रं सुराराध्यमीसंरवीन्वग्निरेतं नेत्रं दिषड्बाहुसंशोभितम् नारद अगश्च कण्वात्रिजाबालि वाल्मीकिव्यासादि सङ्कीर्तितम् <coughs> देवराट्पुत्रिकालिङ्गिताङ्गं नन्दनं विष्णुरूपं महोग्रम् उदग्रं सुतीक्षं महादेववक्त्राब्जभानुं पदाम्भोजसेवा समायुत भक्तालिसंरक्षणयात्तचित्तम् उमा सर्वगङ्गाग्निषट्कृत्तिका विष्णुब्रह्मेन्द्रदिक्पालसम्पूत सद्य सद्यत्र निर्वर्तितोक्तृष्टसुश्रीतपोयज्ञसंलब्धरूपम् मयूराधिरूढं मयूराधिरूढं भवां भोधिपोतं गुहं वारिजाक्षं गुरुं सर्वरूपं नतानां सरण्यं बुधानां वरेण्यं सुविज्ञानवेद्यं परं पारहीनं परासक्तिपुत्रं जगज्जालनिर्माणपं पालनाहार्यकारं वरं सुस्थिरं सुन्दराङ्गं सभक्त्या तरंगाबील सुसौंदगांसुस्थैर्युक्त द्विष्बासख्यायुधश्रेणीरम्यम महा महापावाग्निमेघमो प्रसन्नमचित प्रभाव सुपूजा सु, सुतृप्त समलोकलखंड स्वूप सुतेजोम दिव्यूप दिव्य भवध्वानायूर्य धरोन्मीलितां भोजनेत्रं सुरानेकसम्पूजितं लोकसस्तं सम्पूजितं लोकसस्तं सुहस्तादृतानेकशस्त्रं निरालम्बमाभासमात्रं निरालम्बमाभासमात्रं शिवशिखामध्यवासं पुरं धाममाध्यान्तहीनं समस्ताघारं समस्ताघहारं सदानन्ददं सर्वसम्पत्प्रदं सर्वरोगपहम् भक्तकार्यार्धसम्पादकं सहस्रार्कशङ्कासौवर्णहाराणि संशोभितं षण्मुखं कुण्डलानां विराजत्सुकान्त्यं चित्तेर्गण्डभागैः सं सुसंशोभितं भक्तपालं भवानीसुतं देवमीशं स्वत्कटाक्षं भजे सर्वपुत्रं भजे कार्तिकेयम् भजे सर्वुत्रं भजे का भजे पावते भजे पापनाश भजे बाहुलेय भजे साधुपालम भजे सर्प भजे सर्प भजे भक्तिलभ्यम भजे रत्नभूषम भजे तारिकारिधर वक् सखिस्त स्वरूपं कटिंस्तह कुमारं भजे महादेव संसार पंकाब्धि सम्मग्नमज्ञानिनं पापभूयिष्ठमार्गे चरं पापशीलं पवित्रं कुरुत्वं प्रभो त्वत्कृपावीक्षणैर्मां प्रसीद प्रसीद प्रपन्नार्तिहराय संसिद्ध मां पाहि पाहि वल्ली स श्रीदेवसेने स तुभ्यं नमो देवदेवेश सर्वेश सर्वात्मकं सर्वरूपं परं त्वां भजेऽहं भजेहं भजेऽहम् वल्ली देवसेना समेत सुब्रह्मण्येश्वम् तुं सञ्जिल् पदिपोर् पलितु पलित्तु तोङ्ग् நிஷ்ணியையும் கைகூடும் நிமலரருள் கந்தர் சஷ்டி கவச்சந்தி குரல் பெம்பா அமரர் இடத்தீர அமரம் குமரன் அடி செஞ்சி குறி சஷ்டியை சஷ்டியை நோக்க சரவணபவனார் சிஷ்டருக்குதவம் செங்கதிர் பிலோன் பாதம் இரண்டில் வா பண்மண் பண்மணி சதங்கை கீதம் பாட கிங்கிணியாடமையா நடயம் நடனம் செய்யம் மயில் வாகனனார் கெயில் பெலால் கெயில் கெயில் பெலால் இணை காக்கப் பென்று வந்து வர வர பேலயுதனார் வருக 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 மயிலோன் வருக வருக இந்திரன் முதலா ஏண்டிசை போற்ற மந்திர வடிவேல் பருக வருக வாசவன் மருகா வருக வருகேச குரமகள் நினைவோன் வருக அருமுகம் படைத்த ஐய வருக நீரிடும் பேலவன் நித்தம் வருக சிறகிரி பேலவன் சீக்கிரம் வருக சரஹண பவனார் சொலுதியல் வருக ரரஹணர रि विभवन सरहणवीरा नमो नमः विभवसरहन निरनिरनिरन श्रीवल्लीदेवसेना समेत सुब्रह्मण्येश्वरस्वामिने नमः ప్రమోగృహేలక్ష్మీరాష్ట్రయా ముఖ్యత సంతతదశీరస్ సమస్తమంగ నిత్యశీరస్ మంగళాని భూసుబ్రమణ్యేశ్వరస్వామీకి ఆంజనేయస్వామీ కీ ni ajaran saya kepada